दशमस्कन्धः अथ सप्तषष्टितमोऽध्यायः 67th chapter रागम् आनन्दभैरवी। राजोवाच भूयोऽहं श्रोतुमिच्छामि रामस्याद्भुतकर्मणः अनन्तस्य अप्रमेयस्य यदन्यत् कृतवान् प्रभुः। श्रीशुक उवाच नरकस्य सखा कश्चित् द्विविधो नाम वानरः सुग्रीव सचिव सोत भ्राता मैन्दस्य वीर्यवान् सख्यस्योपचितिं कुर्वन् वानरो राष्ट्रविप्लवम् पुरग्रामाकरान् घोषान् अदहन् वह्निमुत्सृजन् क्वचित् शैलानुत्पाट्य तैर्देशान् समचूर्णयत् अनर्थान् सुतरानेव यत्रास्ते मित्रः हरिः क्वचित् समुद्रमध्यस्थो दोर्भ्यामुक्षिप्य तज्जलम् तेषानागायुतः प्राणो वेलाकुलानमज्जयत् आश्रमा ऋषिमुख्यानां कृत्वा वनस्पतीन् अदूषयच्चक्रन्मूत्रे अग्नीन् वैतानिकान् खलः पुरुषान्योषितो दृप्तः श्माभृद्रोणी गुहासु सह निक्षिप्य चाभ्यदाच्छैलैः पेशस्कारीव कीटकम् एवं देशान् विप्रकुर्वन् तूषयंश्च कुलस्त्रियः श्रुत्वा सुललितं गीतम् गिरिं रैवतकं ययौ तत्रापश्यद्यदुपतिं रामं पुष्करमालिनं सुदर्शनीय सर्वाङ्गं ललनायूतमध्यगं गायन्तं वारुणीं पीत्वा मदविह्वललोचनं बिभ्राजमानं वपुषा प्रभिन्नमिव वारणौ दृष्टशाखा मृगशाखाम् आरूढः कम्पयन् ध्रुवान् चक्रे किल किला शब्दमात्मानं सम्प्रदर्शयन् तस्य दार्ढ्यं कपेर्वीक्ष्य तरुणो जाति चापलाः आस्य प्रिया विजहसूः बलदेव परिग्रहाः ताहेलयामास कपिः भ्रूक्षेपैः सम्मुखादिभिः दर्शयन् स्वबुधं तासां रामस्य च निरीक्षतः तं ग्राम्णा प्राहरत्युद्धः बलः प्रहरताम्बरः सवञ्चयित्वा ग्रावानं मदिराकलशं कपिः गृहीत्वा एलयामास दूर्तस्थं कोपयन् हसन् निर्भित्य कलशं दुष्टो वासांस्यास्फालयद्बलम् कदर्थीकृत्य बलवान् विप्रचक्रे मदोद्धतः तं तस्य विनयं दृष्ट्वा देशांश्च तदुपद्रुतान् क्रुद्धो मुसलमादत्त फलं चारिजिगांसया विविधोऽपि महावीर्यः शालमुद्यम्य पाणिना अभ्येतदरसा तेन बलं मूर्धनि ताडयत् तं तु सङ्कर्षणो मूर्ध्नि पतन्तं वचलो यथा प्रतिजग्राह बलवान् सुनन्देनाहनच्छतम् मुसलाहतमस्तिक्ष्को विरेचे रक्तधारया गिरिव्यता गैरिकया प्रहारं नाम चिन्तयन् पुनरन्यं समुक्षिप्य कृत्वा निष्पत्रमोजसा तेनाहनत्सु संक्रुद्धः तं बलशतदाच्छिनत् ततोऽन्येन रुषा जग्ने तं चापि शतदाच्छिनत् एवं युध्यन् भगवता भग्ने भग्ने पुनः पुनः आकृष्य सर्वतो वृक्षान् निर्वृक्षमकरोद्वनम् ततो मुञ्जच्छिलावर्षम् बलस्योपर्यमर्शितः तत्सर्वं चूर्णयामास लीलया मुसलायुधः सबाहूतालसङ्काशो मुष्टीकृत्य कपीश्वरः आसाद्य रोहिणी पुत्रम् ताभ्यां वक्षसि अरूरुजत् यादवेन्द्रोऽपि तं दोद्भ्यां त्यक्त्वा मुसललाङ्गले यत्रावभ्यर्दयत् क्रुद्धः सोपदद्रुदिरं भवन् चकम्पेतेन पतता सतङ्कः सवनस्पतिः पर्वतः कुरुशार्दूल वायुना नौरिवाम्बसि जय शब्दो नमः शब्दः साधु साधु इति चाम्बरे सुरसिद्ध मुनीन्द्राणाम्
आसीत् कुसुमवर्षिणा एवं निगत्यद्विविधम् जगद्यतिकरावहम् संस्तूयमानो भगवान् जनैः स्वपुरमाविशत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे विविधवधो नाम सप्तषष्टितमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।